कृपया सर्वे म्यूट भवन्तु। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसार परमाम् आज्ञा जगद्व्यापिनीम् वीणापुस्तकधारिणीम् अभयदाम् जाड्यान्धकारापहाम्। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। पार्वती परमेश्वरौ। सर्वेषाम् आगतानां स्वागतं करोमि। अस्मिन् वर्गे केचन जनाः नूतनाः सन्ति। तेषां कृते एतावत् जाता कथायाः किञ्चित् पुनस्मरणं करोमि। वयं तस्य किं रिविजन् कुर्मः। लघु सूक्ष्मरूपेण कथायाः साररूपेण वयं परिवर्तनं तस्य कुर्मः। वागर्थाविव सम्पृक्तौ इत्यनेन श्लोकेन कविः कालिदासः इत्यस्य नाटकस्य आरम्भं करोति। एतत् बृहत् कार्यम् अस्ति। एतस्मात् कारणात् शिवपार्वत्योः आशिषः आवश्यकता वर्तते। अनेन सः सम्पूज्यते। अनेन अनन्तरं श्लोकद्वयेन स्वस्य असामर्थ्यम् अपि अ, कविना प्रदर्शितः। कुतः अयं वंशः, कुतः अहम् एकः लघुः कविः इति कवि वदति। अनन्तरं श्लोकचतुष्टयेन अथवा पञ्चभिः श्लोकैः रघूणां राज्ञानां वर्णनमस्ति। कीदृशाः आसन् ते सर्वे जनाः। ते बलशालिनः, बुद्धिशालिनः, गुणवन्तः। यदा सम्यक् यथा यथा तस्मिन् जीवने सम्यक् यदा बाल्यावस्थायां सम्यक् शिक्षा अधीताः, तस्य यदा यौवने सम्प्राप्ते पुनः राज्यस्य उपभोगं तथा अ, वैवाहिकजीवनस्य अपि उपभोगं कृतवन्तः। यदा वृद्धावस्थायां सम्प्राप्ते ते वनं गत्वा अथवा राज्ये अपि स्थिता, परन्तु सदा प्रजायाः सेवायां तत्पराः सन्तः तनुः त्यागं कुर्वन्तः आसन्। अनन्तरम् एतस्मिन् पवित्रवंशे दिलीपः इति नाम्ना अ, जनस्य जन्म अभवत्। पवित्रतरः इति वदति। एतस्मिन् पवित्रवंशे इतोपि पवित्रतरः दिलीपस्य जन्म अभवत्। अनन्तरं कीदृशः दिलीपः आसीत् एतस्य वर्णनं बहुभिः श्लोकैः कविना कृतः। बाह्यस्वरूपं कथम् आसीत्, अन्तःकरणं कथम् आसीत्, सुशासनं कथं क्रियमाणमस्ति, एतस्य सर्वस्य विषये सः लिखति। व्यूढोरस्को वृषस्कन्दः शालप्रांशुर्महाभुजः बहुबलशाली आसीत्, बुद्धिमान् अपि आसीत्। तस्य
प्रजा तस्य सेनायाः कापि आवश्यकता न वर्तते। अ, तस्य सुदक्षिणा नाम्ना एका पत्नी आसीत्। तयोः तयोः दम्पत्योः सन्ततिः नासीत्। अनेन तौ दम्पती दुःखितौ स्तः। तस्य सन्ततेः अभावस्य कारणं ज्ञातुं कुलगुरोः वसिष्ठस्य आश्रमं प्रति तौ दम्पती गच्छतः। वसिष्ठस्य आश्रमं सम्प्राप्ते तस्मिन् मार्गे ये ये अनुभवाः अभवन् तेषां वर्णनं कविना सम्यक् क्रियमाणमस्ति। पुनः यदा आश्रमं प्राप्तवन्तौ तस्मिन् समये तस्य दृश्य कथमासीत् इति इत्यपि बहु सम्यक् वर्णितः कविना। यदा दिलीपस्य दक्षिणा वसिष्ठ तस्य अ, पत्नी अरुन्धती एतयोः सह मेलनं भवति, प्रणमति तौ दम्पती। तथा वसिष्ठः दिलीपं पृच्छति, तव राज्ये सर्वकुशलं किम् इति। राज्ये सप्ताङ्गानि स्युः। यदा स्वामित्वं स्वाम्यं यथा वदामः, तस्य अ, अमार्त्यं, दोषः, तस्य दण्डः, कोशः, सुरत्, मित्राः, मित्राणि कथम् आसन् सन्ति इति सर्वविषयाः सन्ति। ते सर्वेषु कुशलमस्ति न वा इति पृच्छति। राजा इति वदति यत् तव आशिषेण मम राज्ये सर्वं कुशलमस्ति, प्रजाः अपि शतायुषि जीवन्ति, परन्तु मम सन्ततिः नास्ति। किं करणीयम्? कस्य कारणेन, केन कारणेन मम सन्ततिः न भवति इति वदति। कञ्चित् यथा दिलीपेन एवम् उक्तं, ता वसिष्ठः समाधि अवस्थायां गत्वा तस्य सन्ततेः अवरोधस्य नमस्ते महोदय। कारणं ज्ञातुं प्रयतते। तथा स ज्ञातुं शक्नोति। अनन्तरं दिलीपं कथयति, पुरा कस्मिंश्चित् काले यदा त्वम् इन्द्रस्य सहायम् अथवा सेवां कृत्वा पृथ्वीं प्रति यदा आगच्छन् आसीत्, तस्मिन् समये तव पथि, तव मार्गे सुरभि नाम्ना कामधेनु उपविष्टा आसीत् कल्पतरो वृक्षस्य छायायाम्। तव मनसि एतां राज्ञः एतस्याः राज्ञ्याः विचाराः चलन्तः आसन्। अनेन बहु त्वरया त्वं पृथ्वीं प्रति आगच्छन् आसीत्। अनेन त्वया प्रदक्षिणा न कृता, नमस्कार न कृतम्। दोषः तु सञ्जातः एव। यदा अज्ञानवश अथवा जानन् अपि त्वया दोषः तु कृतः एव। तस्य किं करणीयम्? फलं तु भोक्तव्यमेव। तर्हि सुरभिः दिलीपं शप्तवती, यावत्पर्यन्तं मम सन्ततेः आराधनं न करोषि तावत्पर्यन्तं तव प्रजा अपि न भवति इति। इदानीं शापः सा दत्तवती, परन्तु सुरभिः तु कुत्र अस्ति इति न जानाति। वसिष्ठः दिलीपं ज्ञापयति यत् एतस्मिन् समये सा पातालम् अधितिष्ठति। अस्मिन् समये तत्र न गन्तव्यं, यतोहि तस्मिन् पाताले अ, हा वरुणः दीर्घकालिकयागं करोति स्म। तस्मिन् यागे यत् यत् हविष् सामग्री आवश्यकी तान् प्रदातुं सा सुरभिः तत्र एव स्थिता अस्ति। त्वया न गन्तुं शक्यते। परन्तु तस्याः पुत्री सुदक्षिणा
मम आश्रमे एव असति अस्ति। इदानीम् एतावत्पर्यन्तं वयं कथा श्रुता। गतवर्गे वयं त्रीन् श्लोकान् अधीतवन्तः। यथा स दिलीप वदति, सा शापं दत्तवती, परन्तु केन कारणेन मया न श्रुतं, मम सार्थिना अपि न श्रुतम् इति या वदति। सशापो न त्वया राजन्न च सारथिना श्रुतः, न दत्याकाशगङ्गायाः स्रोतस्योद्दाम दिग्गजे। त्वया श्रापः न श्रुतः, तव सारथिना अपि न श्रुतः। केन कारणेन इति चेत् तस्मिन् समये आकाशगङ्गायाः प्रवाह महन्तं ध्वनिं जनयति स्म। पुनश्च तस्मिन् प्रवाहे दिग्गजाः दिग्नागाः एव स्नानं कुर्वन्तः आसन्। ते अपि महान्तं ध्वनिं जनयन्ति स्म। अस्मिन् ध्वनिं तव सारथी तथा त्वम् अपि इति शापं न श्रुतम् इति कवि वदति। तव दोषः नास्ति, परन्तु अजाननपि परन्तु त्वया दोषः कृतः। अत्र किं करणीयम् इति इदानीम् उपदिशति। ईप्सितं तदवज्ञानाद् विद्धि सार्गलमात्मनः, प्रतिबध्नाति हि श्रेयः पूज्य पूजा व्यतिक्रमः। ईप्सितम्, आत्मानम् ईप्सितम्, इप्सा आप्तुम् इच्छा, to the wish to get something for himself। आत्मनः ईप्सितं बाधते, केन कारणेन बाधते? तदवज्ञानात्, तस्याः अवज्ञा कृता, तेन कारणेन तव ईप्सितं बाधते, आर्गलं भवति। आर्गलम् इत्युक्ते अवरोधकारणं भवति। प्रतिबध्नाति हि श्रेयः पूज्य पूजा व्यतिक्रमः। ये पूज्याः सन्ति, ये पूजाम् अर्हन्ति, तेषाम् आदरः निश्चयेन कर्तव्यः। यदा प्रदक्षिणक्रिया कर्तव्या ते निश्चयेन कर्तव्या। यथा न कुर्मः चेत् अस्माकं श्रेयः प्रतिबध्नाति, रुणद्धि इति कविः वदति। अत्र वसिष्ठः वदति। तर्हि किम् उपायः इति सः इदानीं वदति। 81 श्लोकतः वयम् अत्यस्य पठनम् आरम्भं कुर्मः। अहं शेर् करोमि। एतावत्पर्यन्तं जातायां कक्षायां किमपि सन्देहः अस्ति वा? न महोदय। अस्तु। दृश्यते वा? आं महोदय। आम्। अस्तु। सुता तर्हि शापः अस्ति, तर्हि तस्य परिहारकर्तव्यं कथं कर्तव्यम् इति उपदिशति वसिष्ठः। सुतां तदीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः, आराधय सपत्नीकः प्रीता कामदुघा हि सा। सुतां तदीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः, आराधय सपत्नीकः प्रीता कामदुघा हि सा। सः किं वदति? इदानीं पदच्छेदं वयं न पश्यामः खलु। एतावत्पर्यन्तम् एव सर्वे पश्यन्तु। सुतां तदीयां सुरभेः। इदानीं सुरभिः कामधेनु स्वर्गलोके अपि नास्ति, मृत्युलोके अपि नास्ति। तर्हि कथं किं करणीयं? तस्याः सुता इत्युक्ते नन्दिनी मम आश्रमम् एव अधिवसति। अनेन सुरभेः प्रतिनिधिं कृत्वा ताम् आराधय इति दिलीपः आदिश्यति। सुतां नन्दिन्यां ताम् आराधय इति वदति। So, because Surabhi is not here, she is not accessible, so her daughter Nandini is there in my ashrama.
So you can just make her a pratikruti of Surabhi and you worship her. And आराधय सपत्नीकः शुचिः इत्युक्ते पवित्रः शुचिः सन् सपत्नीकः ताम् आराधय यदा तम् आराधनां करोषि तर्हि किं भवति प्रीता कामदुघा हि सा यदा सा सन्तुष्टा भवति ता अपि सा अपि तव मनोरथान् पूरयति तव मनसि एका इच्छा अस्ति किमपि इष्टं प्राप्तुम् इच्छा अस्ति मम पुत्रः भवेत् मम सन्ततिः भवेत् सा तव मनोरथं पूरयितुं सक्षमा अस्ति इति कविः वदति कोऽपि एकवारं श्लोकं वदति वा एकवारं अहं पुनः वदामि अहं वदामि एकमेकं कृपया पुनः पुनः वदतु सुतां तदीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः आराधय सपत्नीकः प्रीता कामधुघा हि सा अस्तु रीटा भगिनी आरम्भं करोतु पूतां तदीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः आराधय सपत्नीकः प्रीता कामदुता हि सा दुघा दुघा दुःखा हि सा। उत्तम अन्य कोऽपि अहं वदामि महोदय अमृता हा अमृता भगिनी वदतु स्वागतम् सुतां तदीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः आराधय सपत्नीकः प्रीता कामदुघा हि सा। उत्तमं महोदय उत्तमम् सत्या भगिनी आं महोदय सुतां तदीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः आराधय सपत्नीकः प्रीता कामदुःखा हि सा। भवानी महोदय नमस्ते। नमस्ते शुतां तदीयां सुरवेः कृत्वा प्रतिनिधिं शुचिः आराधय सपत्नीकः प्रीता कामदुघा हि सा। वारं वारम् अहं वदामि खलु यदा अनुस्वारस्य परतः वर्गीयव्यञ्जनम् आगच्छति चेत् तस्य वर्गस्य पञ्चमवर्णस्य उच्चारणं भवेत् सुतान्तदीयां सुरभेः सुतान्तदीयां सुतां न सुतान्तदीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः सुतान् न तु सुताम् अहं ओके चिन्तयामि अहं सुतान् एव न न न करेक्टेड् भवन्तं न वदामि सामान्यं रूपेण वदामि सुतान्तदीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः आराधय सपत्नीकः प्रीता कामदुघा हि सा इति पुनः वदामि वा न न आवश्यकता नास्ति दक्षा भगिनी वदति वा सूतान्तदीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः आराधय सपत्नीकः प्रीता कामदुघा हि सा। उत्तमम् उत्तमम् अन्य कोऽपि वक्तुम् इच्छति वा Shall I try, Mahoday? हा मंगई महोदय करोतु सुतां नदीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः आराधय सपत्निकः प्रीता कामदुघा हि सा। उत्तमम् धन्यवाद। उत्तमम् अस्तु चेत् पदविवरणं कः करोति पदच्छेदः पद्मावती भगिनी करोति वा अन्म्यूट् भूत्वा वदतु आं महोदय पदच्छेदः एवं भवति सुतां तदीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः आराधय सपत्नीकः प्रीता
कामदुघा हि सा। उत्तमम् उत्तमम्। इदानीं सन्धिविषये वदति वा? आं महोदय। अस्तु महोदय, मौनस्वारः न वक्तव्यं किल? मौनस्वारः अनुस्वारसन्धिः अस्ति वदतु एव। ये अस्तु। नूतनाः सन्ति तेषां कृते। सुतां तदीयां योगः अस्ति, अत्र मौनस्वारः अस्ति। तदीयां सुरभेः, अत्रापि मौनस्वारः एव। प्रतिनिधिं शुचिः, अत्रापि मौनस्वारः एव अस्ति। सुरभेः कृत्वा यदि मूलरूपेण अस्ति तर्हि अत्र विसर्गस्य जिह्वामूलीय भवति। आराधय सपत्नीकः प्रीता, अत्र विसर्गस्य उपध्मानीयः आगच्छति। कामदुघा हि। महोदय सन्देहः सन्धि नास्ति। तत्तु तदीयं नास्ति न सन्ति महोदय, सन्देहः नास्ति। आम्। धन्यवादः भगिनी, उत्तमं क्रियं। भवान् कन्फ्यूस् करोति। यदि भवती भवति वा न जानाति वा? न वा इति मया द्रष्टव्यं खलु। न भ्रमिता भवामि वा न वा इति टेस्ट् करोति वा महोदय? धन्यवादः। अस्तु। सुतां तदीयां प्रतिनिधिम् अनुस्वारसन्धि यथा भगिनी उक्तवती। सपत्नीकः अधिकं प्रीता विसर्गस्य उपध्मानीयः। अत्रापि स्वरभेः अधिकं कृत्वा विसर्गस्य उपध्मानीयः भवेत्। अस्तु। सर्वे जिह्वामूलीय महोदय, उपध्मानीय। क्षम्यतां, जिह्वामूलीय। सर्वे सन्धिविषये जानन्ति खलु? विसर्गसन्धि वा व्यञ्जनसन्धिविषये? अस्तु। साम सन्देहः? आं महोदय, क्षम्यताम्। वदतु। इदानीम् एव अहं शिक्षाकक्षायां किञ्चित् सन्धि परिचय पठितवती। पठितवती। अतः अहं प्रयत्नं करोमि एतत् सम्यक् अस्ति वा। भवान् अनन्तरं श्लोकं भवती एव वदति खलु? इदानीं सा उक्तवती, सर्वे ज्ञातवन्तः यत् ये सन्धयः सन्ति यत्र। इदानीम् अनन्तरम् अग्रिमे श्लोके भवती वदतु। ओके? No. I can't do it on my own. No, you do it. See, there is nothing to be afraid of. I'm not going to hang you upside down, okay? Let us try. Let us try and do. If you have a problem, we'll try and help you out. There's nothing to worry about. Okay? महोदय, वदतु महोदय। अहम् एकवारं स्तोत्रं पठामि। ओके, वदतु। सुतां तदीयं सुरभेः कृत्वा प्रतिनिधिं शुचिः आराधय सपत्नीकः प्रीता कामदुघा हि सा। उत्तमम्। अत्र सामान्यार्थः यथा अस्माभिः पूर्वं दृष्टं, सम्प्रति अत्र सुरभेः अभावात् तस्याः पुत्रीं नन्दिनीं प्रतिनिधिं कृत्वा पवित्रः सन् नन्दिन्याः आराधनां करोतु। सा सन्तुष्टा भवतः कामनां पूरयति, मनोरथं पूरयति। अवगन्तुं शक्यते वा? अस्तु। भावार्थः। वसिष्ठमुनिः दिलीपम् अवदत्, त्वं कामधेनोः दुहितरं नन्दिनीं कामधेनोः प्रतीच्छायां कृत्वा शुचिः भूत्वा, शुचिः इत्युक्ते पवित्रः भूत्वा सुदक्षिणया सह ताम् आराधय। ततः नन्दिनी प्रसन्ना भूत्वा तव मनोरथं पूरयति। सरलः श्लोकः एव। आङ्ग्लभाषायां, do you then take the daughter of Surabhi as a representative and with your wife propitiate her in a state of purity? For she, when pleased, is the yielder of all the desires. So, कामान्दोक्ति कामदुघा, कामदुघ इति प्रातिपदिकम्। अन्वयार्थं वयं पश्यामः। तदीयां कामधेनोः सुरभेः इमाम्।
इति तद्धितान्तपदं सुतां तुहितरं पुत्रीं नन्दिनीं सुरभेः कामधेनोः प्रतिनिधिं प्रतिच्छायाम्। अनयोः मध्ये सन्धिः अस्ति। अंजना भगिनी वक्तुं शक्नोति वा? प्रतिच्छायाम्। Yeah. There is two I mean, there has to be this is shtu, no. Shtu. Forget about the sutram. Just focus on what is there. Prati adhikam chaya. There are two words. It has been combined. Right? Now you say. Yes. Prati adhikam chaya. Mahodaya. No, sorry. I No. know the Don't be sense afraid. of- Don't be afraid. महोदय चुत्वसन्धि Yeah. Yeah. न सा जानन्ति सा जानाति सा एव वदति वदतु भगिनि। Yeah, yesterday only I heard in the class, but I was Mahodaya, please not now. Please give me some time. I will practice at the end So of the don't be class. afraid. Don't be afraid because I am asking you and calling your name that everyone will hang you. It's not like that. We are all learning together. This is a process of learning. Okay. प्रतिच्छायाम् अत्र ईकार अस्ति ह्रस्वस्वरः अस्ति अनन्तरं छकार अस्ति। यदा छकारः तथा ह्रस्वस्वरय अनयोः मध्ये चकारस्य आगम तुगागम भवति सॉरी तुगागम भवति तकारस्य आगम भवति तर्हि तकारस्य आगम भवति अनन्तरं श्चुत्वं भवति। छकार अस्ति चेत् तकारस्य चकार आदेशः भवति अनेन प्रतिच्छाया इति शब्दः परिवर्तते। यथा परशुना छिन्न परशु छिन्नः इति परशु अधिकं छिन्नः परशु छिन्नः। पदच्छेदः पदः पद अधिकं छेदः पदच्छेदः चकार आगच्छति यत्र। Actually, it is an agama of takara. Then, when you convert to the shutvam, it will when takara will be converted to chakar. So, padachhedah. Anjana Bhagi, अवगन्तुं शक्यते वा? Yes, very clear. महोदय एक संशय प्रथमं दुगागम सन्धि अनन्तरं श्रुत्व सन्धि न श्चुत्वम् आम् ओके अस्तु महोदय तकारस्य एव श्चुत्वं भवति चकार आगच्छति अन्यथा कथम् आगच्छति वदतु। अत्र कृत्वा विधाय शुचिः शुद्धः पवित्रः सपत्नीकः सन् भार्यया सुदक्षिणया सह भूत्वा आराधय त्वं सेवस्व हि यस्मात् कारणात् प्रीता सती प्रसन्ना तुष्टा सती कामदुःखा मनोरथान् पूरयित्री मनोरथानां पूरयित्री भवति। अवगन्तुं शक्यते वा सर्वे? आं महोदय। एतस्मिन् कोऽपि सन्देहः अस्ति वा? अस्तु तदा इदानीं वाक्यविश्लेषणं कुर्मः विभक्तीनाम् अभ्यासं कुर्मः। क्रियापदम् आराधय एकं क्रियापदम् अस्माभिः अध्याह्रियते भवति इति। विभक्तिः प्रथमा विभक्तौ त्वम् एतदपि अस्माभिः अध्याह्रियते। शुचिः सपत्नीकः सा प्रीता कामदुःखा एतानि पदानि प्रथमा विभक्तौ सन्ति। द्वितीया विभक्तौ सुतां ताम् एतदपि अध्याह्रियते तदीयां प्रतिनिधिम् एतानि पदानि द्वितीया विभक्तौ सन्ति। षष्ठी विभक्तौ सुरभेः अव्ययं हि कृत्वा कृत्वा केन कारणेन अव्ययम् अभवत् दक्षा भगिनी वदति वा? अन्य कोऽपि मा वदतु कृपया। क्व प्रत्ययः भवति। कः प्रत्ययः? त्वा प्रत्ययः। त्वा प्रत्ययः भवति अनेन अनेन
किं कारणेन अव्ययं पदं प्राप्नोति इति। Why it True is इति called अन्वयम्? अव्ययम् अत्र आराधय एक निमिष वन एट ए टाइम। धातु त्वा प्रत्यय अस्ति कृ धातु अस्ति कुत्वा प्रत्यय अस्ति तर्हि ये क्त्वान्तारूपा ये शब्दानि स्तप्ताः सन्ति ते सर्वत्र सर्वदा अव्ययानि सन्ति। So you keep this in mind. I will ask you in the middle why this is a avyayam, why I have put it in avyayam. So please do keep it in mind that the pratyanta shabda tva, tumun and lyap pratyayah shabdaः सन्ति ते सर्वदा अव्ययानि भवन्ति। तेषां विभक्ति रूपाणि न स्युः। अस्तु अस्तु वयम् इदानीं भगिनी भवत्याः प्रश्नः आसीत् खलु तृतीया भगिनी आराधय। आं महोदय आराधय उपसर्गपूर्वक धातु किं महोदय? राध इति धातु मध्यम पुरुष लोट लकार एकवचन णिचन्त अस्ति अत्र खलु। अस्तु महोदय। अत्र आराधय इदानीं वयम् अन्वयं प्रति गच्छामः। अन्वयं कथं करणीयं? आदौ क्रियापदं स्वीकर्तव्यम्। अस्मिन् श्लोके क्रियापदम् अस्ति आराधय। आराधय इति क्रियापदं स्वीकृत्य वयं तत् क्रियापदं प्रश्नान् पृच्छामः। आराधय काम् आराधय ताम् एतत् पदम् अस्माभिः अध्याह्रियते। कः त्वम् आराधय काम् आराधय ताम् आराधय कथं भूतः आराधय सपत्नीकः सन् पुनः कथं भूतः शुचिः सन् पवित्रः भूत्वा सपत्नीकः भूत्वा ताम् आराधय किं कृत्वा आराधय प्रतिनिधिं कृत्वा सुरभेः प्रतीच्छायां कृत्वा नन्दिनीम् आराधय। प्रतिनिधिम् इत्युक्ते सदर्शीकृत्य, so like a replica as we say। काम प्रतिनिधिं कृत्वा सुतां कस्याः सुतां तदीयां कस्याः प्रतिनिधिं सुरभेः सुरभेः प्रतिनिधिं कृत्वा तदीयां सुतां सपत्नीकः शुचिः सन् ताम् आराधय। अनन्तरं किं भविष्यति? यदा प्रीताः सति तुष्टाः भवति चेत् सा कामदुघा भवति। कामं दोग्धि कामदुघा कामं दोग्धि दुह धातु तव मनोरथं पूरयति। अवगन्तुं शक्यते? अस्तु इदानीं भवति इति क्रियापदं यत् अस्माभिः अध्याह्रियते भवति का भवति सा भवति कीदृशी सा प्रीता पुनः किं भवति कामदुघा भवति हि निश्चयेन भवति इति। तर्हि सम्पूर्णान्वयः कथं भवति? तदीयां सुतां सुरभेः प्रतिनिधिं कृत्वा शुचिः सपत्नीकः सन् त्वं ताम् आराधय। ताम् इत्युक्ते नन्दिनीम् आराधय। हि सा प्रीता सति कामदुघा भवति इति इत्यर्थः। अस्तु प्रीता प्रीता इत्यर्थे सन्तुष्टा तुष्टा भवति। व्याकरणंशाः समासस्य वयं पश्यामः। सुतां वदति वा कोऽपि? सुताम् एकमेकं कृत्वा हस्तम् उन्नयतु। आकारान्त स्त्रीलिङ्ग सुता सुता शब्दः द्वितीया विभक्ति एकवचनम्।
द्वितीया विभक्तिः एकवचनं। हाँ, उत्तमम्। अत्र सुता इति शब्दस्य का व्युत्पत्तिः इति मया लिखितमस्ति। सु इति प्रसव ऐश्वर्ययोः इति धातुः कृतप्रत्यय अनन्तरं ताप् प्रत्यय। So su is a dhatu which is related to the pregnancy part. Tasya kta pratyayah. Then for the stritvam dhotyaitum ta pratyayah suta iti. Adau suta iti shabda bhavati anantaram ta pratyayasya yojanena suta iti shabdasya nirmanam bhavati. आकारांत स्त्रीलिंग शब्दः द्वितीया एकवचन। भवानी भगिनी। आं महोदय हरि ओम् नदी तदीयां तदीयां वदतु। तस्याः इयं तदीयां तां पुनः एकवारं। तस्याः इयं तदीयां तां। तस्याः इयं तदीयां न भवति, तस्याः इयं तदीया। तदीया अस्तु अस्तु तस्याः इयं तदीया द्वितीया विभक्तौ तदीयाम् इति आगच्छति। अन्तविभक्तिवचनम्। अस्तु अन्तविभक्तिवचनं शब्दस्य कः अन्तः? तदीया तस्याः इदं तदीयाः ताम् इति आगच्छति विग्रहवाक्ये। हाँ, अहं जानामि, वयं सर्वे ज्ञातवन्तः। इदानीं सुता इति तदीया इति शब्दः अस्ति, तस्य अन्तः कः? तद्दिदान्तम् आकारान्त स्त्रीलिंग शब्दः। अस्तु अस्तु when I ask how do you define a shabda, first anta vibhakti vachanam. अस्तु अस्तु So first we start with a, for example, if I say Rama, so akaranta pullinga shabda, then if I have a vibhakti, prathama vibhaktau Ramah iti shabda bhavati. इदानीमेव प्रश्नम् अवगतवती। So, anyway, when you are describing a particular padam, always if it is a nam padam, then anta vibhakti vachanam. If it is a kriya padam, then dhatuhu, then pratyayah, lakarah, purushah. Atmanepadi va parasmepadi va iti ज्ञातव्यम्। क्षम्यतां महोदय। उत्तम। न क्षमां न याचताम्। तस्याः इयं तदीया ताम् इति तद्धितान्त शब्दः आकारान्त स्त्रीलिंग शब्द द्वितीया एकवचनं विस्मृतवती। अस्तु तर्हि सुरभेः सत्यादेवी भगिनी वदतु। सुरभि इकारान्तः स्त्रीलिङ्ग इकारान्तः स्त्रीलिङ्गः षष्ठी विभक्ति एकवचनम्। उत्तमम्। सुरभि शब्दस्य कृत्वा कामेश्वरी भगिनी। कृत्वा क्री धातु कु इत्वा कृत्वा इत्वा प्रत्यय। उत्तमम्। धातुः क्त्वा प्रत्यय अव्ययं भवति। प्रत्यय अव्ययम्। अस्तु अलम्। प्रतिनिधिं मनोरमा भगिनी प्रयत्नं करोति वा? प्रतिनिधिं। आं महोदय। प्रतिनिधिं प्रतिनिधि शब्दः प्रतिनिधि इकारान्त स्त्रीलिङ्गः द्वितीया एकवचनम्। उत्तमम्। इकारान्त पुल्लिङ्ग शब्द द्वितीया विभक्ति एकवचनम्। सदिशि क्रियते इति प्रतिनिधिं। प्रतिरूपं निधीयते। प्रति इति उपसर्गेण सह नि उपसर्गेण सह धा इति धातुः कि प्रत्ययः भवति। So this is a different, little bit of complicated formulation. So we are not going into the details. Shuchihi. Shuchihi. Shuchyate anena iti. Shuchihi. What is the meaning of Shuchihi? Pavitraha.
जिससे पवित्र होता है। शुच्यते अनेन इति शुच्यते इकारांत पुल्लिंग प्रथमा विभक्ति एकवचनम। शुच नपुंसकलिङ्ग नाम हाँ महोदय किम शुचिः नपुंसकलिङ्गनाः वा? दास्या इदानीमेव अहं पठितवती शुचिः इति नपुंसकलिङ्गशब्दस्य शब्दरूपाणि पठितवती। शुचि इकारांत नपुंसकलिंग भवति वा? आम्। अस्तु, पुनः द्रष्टव्यं भवति, एकवारम् अहं द्रक्ष्यामि। तावत्पर्यन्तं चित्तूरु परीक्षायाम् अहं पठितवती। रूपं किं परीक्षार्थं भगिनि? चित्तूरु परीक्षार्थम् अहं पठितवती। तद् शब्दं पुनः पुनः आगच्छति अस्तु, स्म। यदि भवती श्योर् अस्ति चेत् अहं लिखामि अत्र। यावत्पर्यन्तं मया ज्ञायते तावत्पर्यन्तं पुल्लिङ्ग इति शब्दः अस्ति। अस्तु, भवती चालयतु। एकवारं पुनः एकवारं पश्यतु खलु। शुच भवती शुच इति धातु अग्रे चालयतु, अहं दृष्ट्वा प्रत्ययः। शुच इति धातुः व्हाट इज द मूल धातुः? इषुचिर् इति धातु। दिस इज द इषुचिर् इति धातुः। अनन्तरम् इत् संज्ञा भूत्वा तस्य शुचि इति स्थीयते। अनन्तरम् इनि प्रत्यय शब्द। आराधय आराधय तावत् मया पूर्वम् उक्तम् अस्ति। आराधय कः प्रयत्नं करोति? लक्ष्मी भगिनी करोति वा? आं महोदय, प्रयत्नं करोमि। आराधय अकारान्तः पुल्लिङ्गः आराधय इति क्रियापदमस्ति खलु, अस्माभिः दृष्टं। तर्हि पुल्लिङ्गशब्दः न भवेत्। क्षम्यतां महोदय। आराधय क्रियापदम् आ उपसर्गपूर्वक रात् धातोः लोट् लकारः मध्यमपुरुष एकवचनं निजन्तरूपम्। राध संसिद्धौ इत्युक्ते टु अकम्प्लिश्। भवानी भगिनी वक्तुम् इच्छति वा? महोदय, स्पष्टमेन उक्तवती। शुचिः शब्दं नपुंसकलिङ्गम् एव। धन्यवादः। धन्यवादः। स्थाप्यते एव। आराधय आङ् इति उपसर्गः अस्ति। वयं साधारणरूपया आ इति वदामः, परन्तु तस्य सम्पूर्णम् अस्ति आङ्। आङ् इति उपसर्गः अस्ति। राध संसिद्धौ धातुः टु अकम्प्लिश्, टु मीनिंग इज टु अकम्प्लिश्। णिच् प्रत्ययः लोट् लकारे मध्यम पुरुष एकवचन परस्मैपदी रूपम्। आराधय। शुचिः द्वौ अपि साधु इति दृश्यते। शुचिः अपि भवति, शुचि अपि भवति। शुचि इज नपुंसक, शुचिः इज पुल्लिंग। तर्हि मया सम्यक् एव लिखितम् इति। In fact, it has strilinga also. Shuchi is there in all the three lingas. Alti Bhagini. Vibhakti. शुचिः प्रथमा विभक्तौ। Vibhakti कैसे? See from the meaning. Both are available in the dictionary. आराधय आङ् इति उपसर्गेण सह राध इति धातोः णिच् प्रत्ययः लोटि मध्यम पुरुष एकवचन परस्मैपदी रूपम्। सपत्नीकः सपत्नीकः कः वदति? अहं प्रयत्नं करोमि वा? वदतु। सपत्नीकः पत्नीकः पत्नी सह। सह इति पदेन सह का विभक्ति भवति? पत्न्या। रीटा भगिनी मा वदतु। कामेश्वरी भगिनी। सा पत्नीकः सह इति भवति। पत्न्या सह इति पत्न्या सह वर्तते इति सपत्नीकः। पत्नी सह।
इदानीं लिङ्गविभक्तिवचनम् अकारान्त पुल्लिङ्गः प्रथमा विभक्ति एकवचनम्। उत्तमम्। अत्र सः पूर्वपदबहुव्रीहि समासः अस्ति। पत्न्या सह पूर्वपदबहुव्रीहि समासः सः अस्ति। तर्हि पत्न्या सह वर्तमान अथवा वर्तते इति सः पूर्वपदबहुव्रीहिः समासः। कारान्त पुल्लिङ्ग प्रथमा एकवचनम्। अस्तु। प्रीता प्रीता महोदय एकनिमिषं। वदतु। अहं पुस्तकं शब्दमञ्जरी द्रक्ष्यामि। शक्यते वा द्रष्टुं शक्यते वा? वयं द्रष्टुं शक्नुवन्ति। न दृश्यते किल? न दृश्यते, परन्तु चिन्ता मास्तु, अहं पठामि। अत्र शुचिः शब्दः इकारान्त नपुंसकलिङ्गः प्योर् इति अर्थः। शुचि शुचिनी। अत्र शब्दकल्पद्रुमे मया दृष्टम् इति पुल्लिङ्ग शुच्यति अनेन इति लिखितमस्ति। शब्दकल्पद्रुमे इति अस्ति चेत् शुच्यति अनेन इति लिखितमस्ति। मया किं कर्तव्यं भवतु वदतु। अस्तु महोदय, क्षम्यताम्। I am confusing you all. No problem. अत्र शुचिः स्त्री अपि भवति, शुचिः पुल्लिङ्ग अपि भवति। त्रिषु लिङ्गेषु भवति। शुच् अधिकम् इन् इति प्रत्ययः शुद्ध यथा वयं यदा पुल्लिङ्गशब्दस्य विशेषणं कुर्मः चेत् शुचिः इति पुल्लिङ्गशब्दे भवति। विशेष्यविशेषणयोः भावः भवति खलु। शुचिः दिलीपः, शुचिः सुदक्षिणा, शुचिः किं वदामि मित्रम्। शुचिरुचि इति भवति न तत्। शुचि शुचिरुचि। शुच् धातु इषुचिर् इति धातु अस्ति। इषुचिर् धातु। अस्तु। सपत्नीका प्रीता। का वदति वा? प्रीता। प्रयत्नं करोति वा? प्रीता। So first you have to see whether it is a naam padam or a kriya padam. Now decide, try to see what is it, a naam padam or a kriya padam. नाम पदम अस्ति। अनन्तरं किं वक्तव्यं? नाम पदम अस्ति चेत् बहुषु शब्देषु नामपदानि ये धातुजनाः, मतलब धातुजाः इत्युक्ते कमिंग आउट फ्रॉम अ धातु। most shabdas are krudantas coming from a dhatu, or tadhitanta coming from a tadhita shabda. So if you are trying to find out a Vitpatti of a particular word, so these are all Kridanta Shabdaha. So Prita. So definitely there will be a Dhatu and a Prakruta Pratyaya. Okay, here Prita, Priya iti Dhatoho Kata Pratyaya. Anantaram Tap Pratyaya. Prita. Priya. Prinane Tupti Karane. Trupti Karane iti Dhatoho कता प्रत्ययः ताप प्रत्यय स्त्रीत्वं द्योतयितुं तस्य ताप प्रत्यय भवति। आकारान्त स्त्रीलिंग शब्द प्रथमा विभक्तौ एकवचन। So when we are making a word, as I have already explained before, first we come to the akarant or the pullinga shabda. Then depending by adding a stri pratyaya, we are getting either an akaranta shabda और ईकारांत शब्द। यथा गुणिन् इति प्रातिपदिकम् अस्ति, पुल्लिंगे गुणी इति शब्दः भवति प्रथमा विभक्तौ, स्त्रीलिंगे गुणिनी इति भवति। कामदुघा, कामान् दुग्धि अथवा कामं दुग्धि उपपद समासः। दुह धातोः
काम अधिकं दुः अधिकं कः कः इति कश्चित् प्रत्ययः अधिकं ताप् काम दुःखा इति had it not been a स्त्री प्रत्यय then काम दुःख इति शब्दः भवति पुल्लिङ्गे अपि भवितुं शक्यते सा दकारान्त तत् सर्वनाम शब्दः स्त्री प्रथमा एकवचनं सरल शब्दः तर्हि अस्मिन् श्लोके किमपि सन्देहः अस्ति वा एकवारं पुनः पश्यामः सुतां तदीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः आराधय सपत्नीकः प्रीता कामदुघा हि सा एतस्मिन् संशयः न वर्तते खलु अस्तु अग्रिमं श्लोकं पश्यामः कामदुःख इत्युक्ते कामं मनोरथं दुग्धि कामदुघा मनोरथं पूरयति इच्छा प्रदात्री इच्छानुसारं प्रदात्री यथा दिलीपः एवं वदन् अस्ति तस्मिन् समये एव नन्दिनी वनात् प्रत्यागता इति वादीन एवास्य होतुराहुतिसाधनम् अनिन्द्या नन्दिनी नाम धेनुराववृते वनात् इति वादीन एवास्य होतुराहुतिसाधनम् अनिन्द्या नन्दिनी नाम धेनुराववृते वनात् एकवारं कोऽपि वदतु प्रयत्नं करोतु अहं वदामि रीटा भगिनी वदतु इति वादेन एवास्य होतुराहुतिसाधनम् अनिन्द्यानन्दिनी नाम धेनुराववृते वनात् उत्तमम् उत्तमम् अन्य कोऽपि वक्तुमिच्छति वा पूर्णं करोमि भवानी महोदय वदतु इति वादिन एवास्य होतुराहुतिसाधनम् अनिन्द्यानन्दिनी नाम धेनुराववृते वनात् उत्तमम् लक्ष्मी वेम्पति भगिनी अहं वदति वा इति वा सारी इति वादिन वा एवास्य होतु हेतुराहुतिसाधनम् होतु होतु क्षम्यताम् इति वादिन एवास्य होतुराहुतिसाधनम् अनिन्द्यानन्दिनी नाम धेनुराववृते वनात् अनिन्द्यानन्दिनी नाम धेनुराववृते वनात् अनिन्द्यानन्दिनी नाम धेनुराववृते वनात् वदामि वा इदानीं कोऽपि वदति वा कामेश्वरी भगिनी वा इति वदतु वादित एवास्य वादीन वादिन एवास्य होतुराहुति साधनम् अनिन्द्यानन्दिनी नाम धेनुराववृते वनात् धेनुराववृते वनात् उत्तमम् उन्नतम् अन्य कोऽपि देवकी अहं वदामि महोदय देवकी महोदय वा एकवारं मुखं दर्शयतु पार्टिसिपेट् करोतु इति अहं प्रार्थये अहं वदामि महोदय सुब्बाराव महोदय वदतु यति वादिन एवास्य हेतुराहुति साधनम् होतु इति वादिन एवास्य होतुराहुति साधनम् अनिन्द्यानन्दिनी नाम धेनुराववृते वनात् उत्तमम्
देवकी आमोदं महोदय वा प्रयत्नं करोषि वा? शङ्कर महोदय वदतु। इति वादिन एवास्य होतुराहुति साधनम् अनिन्द्यानन्दिनी नाम तेनुराववृते वनात्। उत्तमम्। अद्य किं यावत् यथा दिलीपः वसिष्ठः दिलीपं वदति तस्मिन् समये एव नन्दिनी वनात् प्रत्यागता इति अस्मिन् श्लोकस्य अर्थः। इति वादीन एव अस्य होतुः आहुति साधनम्। होतुः इत्युक्ते वसिष्ठस्य आहुति साधनं सः यागादिकर्मं करोति। तस्य यागस्य ये साधनानि भवेयुः तस्य पूर्णार्थं सा एव अत्र विद्यमाना अस्ति। अनेन आहुति साधनम् इति। अनिन्द्या अगर्ह्या तस्य निन्दा न करणीया प्रशंसनीया सा नन्दिनी नामधेयं तस्या धेनुः आववृते वनात् प्रत्यागच्छति आजगाम इति अर्थः। इति वादीन एवास्य होतुराहुति साधनम् अनिन्द्या नन्दिनी नाम धेनुराववृते वनात्। तक्षा भगिनी पदच्छेदं करोति वा? इति वादिन अस्य वादीन नास्ति, वादीनः। सॉरी, एक निमिषम्। इति वादिनः स्वर अस्ति चेत् विसर्गस्य लोपः भवति। इति वादिनः एव अस्य होतुः विसर्गस्य रेफादेश भवति आहुतिः। इदानीं केवलं पदच्छेदं करोतु। आमाम्। इति वादिन एव अस्य होतुः आहुति साधनम् अनिन्द्या नन्दिनी नाम धेनुः आववृते वनात्। इदानीं सन्धिविषये कोऽपि वदति वा? सर्वैः केन कारणेन वीडियो न उद्घाटयति न जानामि किम् अभवत्। करोमि वा? अहं वदामि महोदय। महोदय अहं वदामि। So it is very difficult for me at least. So if I don't see you guys, I can't teach as simple as this. I can't teach a blank screen. That's why I keep on requesting to please, as far as possible, keep your video on. So iti vadina evasya hoturahuti sadhanam. Asya hotuhu kaha vasishthaha. होतुः षष्ठी विभक्ति भवति। अस्य होतुः आहुति साधनम्। होतुः यज्ञकर्तुः। यज्ञकर्तुः यः यज्ञं करोति। होतृ शब्द तस्य षष्ठी विभक्ति होतुः। होतुः आहुति साधनम्। तस्य यागादिका प्रकारान्त शब्द। होतृ इति शब्द तस्य षष्ठी विभक्ति होतुः आहुति साधनम्। यदा यागादि कर्म कुर्मः तस्यां ये आहुतयः आवश्यकी ते प्रदात्री, तेषां प्रदात्री अस्ति सा नन्दिनी। वादिनः तथा एवं वदति सति वादिनः इति नकारान्त शब्द षष्ठी विभक्ति। वादिनः अस्य होतुः आहुति साधनम् अनिन्द्या न निन्द्या अनिन्द्या अगर्ह्या सो प्रशंसनीया सो blameless without any blemish अनिन्द्या धेनुः वनात् आववृते प्रत्यागता आजगाम।
So as Vasishtha was speaking about Nandini, Sakshat Nandini came from the Vana, from the jungle, after having all this grazing and all. तर्हि सन्धि विषये कोऽपि वदति वा अस्मिन्? अंजना भगिनी सन्धि वदति। एका शङ्का अस्ति। हाँ। न न महोदय महोदय प्रयत्नं करोतु, केन कारणेन न वदसि, वदतु। अहम् इदानीम् एव सन्धिविषये हाँ, किञ्चित् चिन्ता मास्तु। वयं वर्गे किं किं कुर्मः, वयं पठामः खलु। So this is not your exam, we are all learning together. प्रयत्नं करोतु। महोदय किं भवति, अधिकं अधिकं किं भवति, दोषाः भवन्ति खलु। इतोपि अधिकं किं जातम्? न जानामि महोदय। महोदय अहं वदामि। एकवारं समयं ददातु, सर्वे पठित्वा अहम् आगच्छामि। आवश्यकता नास्ति, अस्माकं मनसि आवश्यकं, पठित्वा न आगन्तव्यं खलु। This should become as a second habit. They should form as a second habit. So as soon as we see the word, it should immediately flash in our mind. Right? I'm not giving you the 10 shabda that you have to mug up and come to my class. What is the sandhi in between? No. That should come as a habit. Iti vadinah eva asya hotuhu ahuti sadhanam anindya nandini nama धेनुः आववृते वनात् इति पदानि सन्ति। मंजु भगिनी नमो नमः महोदय। नमो नमः, वदतु। हेतुराहुति साधनं संधि अस्ति, र रेफ संधि कः संधि इति वक्तव्यं खलु। होतुरा में आप हिंदी में बोलिए, कोई बात नहीं, हिंदी में बोलिए। हाँ, मतलब र रेफ जो है संधि आया हुआ है। तो कहाँ से आया रेफ? ये विसर्ग में होतुहु जो है जब विसर्ग के साथ में आ होता है, तो जब दोनों जुड़ते हैं तो रेफ का आदेश होता है। ठीक है, तो इसलिए तो जब आप बोलते हैं रेफ आएगा तो सबसे पहले आपको ये बोलना पड़ेगा कि विसर्ग को रेफ आदेश हुआ। हाँ, रेफ खाली रेफ आदेश हुआ बोल से नहीं होगा, किसको क्या आदेश हुआ वो भी तो बोलना पड़ेगा। रेफ आदेश हुआ विसर्ग को। हाँ, विसर्ग को रेफ आदेश हुआ। हाँ, सेम धेनु रावृते राववृते में सेम यही बात है। आववृते, ठीक है। हाँ, और ये दोनों में वही रेफा आदेश हुआ है। विसर्ग से रेफा आदेश। विसर्ग से रेफा आदेश हुआ है। और क्या संधि है? और संधि है यहाँ पर वादिनः एव, तो यहाँ पर भी जो है इसका लोप हुआ है, विसर्ग का लोप हुआ है। क्योंकि अ और ए का जब ये होता है तो उसमें स्वर में अ और ए स्वर्ग जब जुड़ते हैं तब वो इसका लोप हो जाता है, विसर्ग का लोप हो जाता है। लेकिन तो हम लोग ने तो पढ़ा था अ और ए जुड़ने से वृद्धि संधि होती है। हाँ, वृद्धि संधि होती है। हाँ, तो यहाँ पर क्यों संधि नहीं हुई, वृद्धि संधि नहीं हुई? अनेकोपि मां वदतु कृपया। क्योंकि वो उसका अंतिम वर्ड है इसका, जैसे त थ द ध न उसका 5वां वर्ड है और उसके साथ तो वो एक अनुस्वार हो गया। अनुस्वार के साथ में जब नहीं, का आप समझिए, शब्द दोनों क्या है, वादिनः और एव, ये आपने बताया ना, वादिनः और एव। तो आपने विसर्ग का लोप कर दिया तो क्या बचा? वादिन और एव। हाँ, तो वादिन शब्द अब बोलते हैं तो अकार में अकार, ह्रस्व अकार सुनाई देता है आपको, और उसके बाद में एकार है। तो इसके हिसाब से, सूत्र के हिसाब से उसकी वृद्धि संधि होनी चाहिए थी। वो एवास्य वृद्धि संधि है, एव प्लस अस्य। नहीं, एवास्य वृद्धि संधि नहीं है। आप मेरा क्वेश्चन आप समझ पाई, मैंने क्यों पूछा आपको? हाँ जी। सपोज करिए वादिनः है, उसमें
ह्रस्व आकार के बाद में विसर्ग है और उसके बाद में एव वो शब्द है। ठीक है, तो आपने जो बताया कि ह्रस्व आकार के बाद में विसर्ग होने के बाद में दूसरा कोई स्वर होता है तो विसर्ग का लोप होता है, समझ गया। परंतु अब क्या बचा, वादीन और एव, तो ये दोनों के बीच में भी संधि होनी चाहिए थी, क्यों नहीं हुई? इसमें आपको देखिए गुण संधि नहीं है तो इसमें वृद्धि संधि होनी चाहिए थी। समझ में आ रहा है मैं क्या पूछ रहा हूं आपको? एक्चुअली ये कल क्यों ही नहीं? पढ़ा है मैंने, ये वाला मैंने कल ही पढ़ा है। सबको क्या कल ही पढ़ा था क्या ये सब? हाँ, कल क्या हुआ, एक देखिए महोदय ने संधि करवा रहे थे तो उन्होंने जहाँ लोप हो देखिए रहा है हाँ, लोप तो हो रहा है तो एक बार आप ध्यान रखें, जहां पर भी लोप होता है उसके बाद में और कोई भी संधि नहीं होती। वंस अ लोप इज डन, उसके बाद में जो संधि मिलती भी है, गुण संधि भी हो, वृत्ति संधि भी हो, और कोई संधि नहीं होगी। यदि एचो यवा यावह में अयादि संधि करते हैं उसमें भी व्यकार और यकार का लोप होता है, और लोप करने के बाद में भी अभी कोई भी संधि अवेलेबल है तो हम लोग लोप के बाद संधि नहीं करेंगे। ठीक है, ये आप मन में रखिए। मैं इसीलिए बार बार आपको उलझाने की कोशिश कर रहा था कि आप ये जानती हैं या नहीं जानती। नहीं जानती थी। हाँ, तो ये आप कृपया ध्यान में रखें और सभी ध्यान में रखें, कोई भी चीज, कोई भी वर्ण का लोप होता है, आदेश होता है संधि में, उसके बाद में और कोई संधि नहीं होती ये दोनों के बीच में। ठीक है, जी भी लिख लेती हूँ। जी महोदय, धन्यवाद महोदय। अच्छा, और एक प्रश्न है, गौहो और धेनु दोनों के बीच में क्या भिन्नता है? अनयोः मध्ये को भेदः? गौः धेनुः। I can tell. वदतु, यः कोऽपि वक्तुमिच्छति वदतु। गो is a द्विलिङ्गक शब्दः। गावः is a milking cow and gohu is a non-milking cow. वृषभ नहीं, ऐसा नहीं है, नजदीक में है, काफी काफी नजदीक में है। धेनु जो है वो नव प्रसूता, इसको अभी अभी बच्चा हुआ है वो नव प्रसूता है, उसको धेनु बोलते हैं। और जो गो शब्द है वो ओकारांत उभयलिंगी शब्द है, वो पुल्लिंग में भी यूज होता है और स्त्रीलिंग में भी यूज होता है। परंतु जो हमें जो जो गो है, वो जो नव प्रसूता है, जिसको अभी अभी बछड़ा हुआ है, उसी को धेनु बोला जाता है, उसको गौहो नहीं बोला जाता। सो दिस इज द टेक्निकल डिफरेंस। महोदय सा धेनुः स्त्रीलिंगे अस्ति एव, हाँ, तो अत्रापि लिंगम् अपि लिंगम परिवर्तते, भिन्नम् अस्ति। परंतु यदा वयं गो शब्दस्य स्त्रीलिंगमेव स्वीकुर्मः तर्हि अनयोः मध्ये को भेदः भवति? गौः उभयलिङ्गम् अपि धेनुः। भवति वा? हाँ, गोः उभयलिंगी शब्द अस्ति, परन्तु यदा वयं स्त्रीत्वं द्योतयितुं, यदा नन्दिनी अत्र नास्ति, सुरभिः अस्ति, सुरभिः अस्मिन् समये नवप्रसूता नास्ति खलु, तर्हि तस्याः कृते वयं गौः इति शब्दस्य प्रयोगं कर्तुं शक्नुमः, परन्तु नन्दिन्याः कृते न कर्तुं शक्नुमः, यतोहि सा नवप्रसूता। Got it? आम् महोदय, नूतनविषयं दत्तं धन्यवादः भगिनि। Yes. समं शृणोमि। अस्तु धन्यवादः। अस्तु, इति वादिनः एव अस्य होतुः आहुतिसाधनम् अनिन्द्या नन्दिनी नाम धेनुः आववृते वनात्। एतानि पदानि सन्ति। सन्धिः वादिनः अधिकम् एव विसर्गलोपः, एव अधिकम् अस्य सवर्णदीर्घ संधि इति भवती न उक्तवती खलु मंजु भगिनी? एव अधिकम् अस्य सवर्णदीर्घ संधिः, होतुः अधिकम् आहुति विसर्गस्य रेफादेशः, धेनुः अधिकम् आववृते विसर्गस्य रेफादेशः।
अस्तु, सामान्यार्थं पश्यामः। सुरभेः प्रतिनिधित्वेन तस्याः सुतां पूजयतु इति यदा मुनिः वसिष्ठः उक्तवान् तदा एव वसिष्ठस्य यज्ञसामग्रीं दध्यादिकं पूरयन्ती साक्षात् नन्दिनी वनात् प्रत्यागता आगता। इदानीं त्वं नन्दिनीं सपत्नीकः सन् सेवस्व, यतः सा प्रसन्ना भूत्वा मनोरथदात्री भवति इति वसिष्ठः दिलीपम् आह। एवं कथयतः एवं हवनशीलस्य होतृभवनशीलस्य वसिष्ठस्य यज्ञे दध्याज्यादिनि जो, so what is the difference? So this is a samasta padam, दध्याज्यादिना। दधि आज्यम, आज्यम इत्युक्ते घृतम, आज्यम इत्युक्ते घृतम, दधि आज्यम एतानां यदा प्रदातॄणां हवनशीलस्य पंचगव्यं वयं वदामः। पंचगव्यम् इति आवश्यकता वर्तते खलु। क्षीरं, दधि, घृतं, गोमूत्रं, गोमयम्, एतानि पञ्चद्रव्याणि सन्ति। तर्हि महोदय वदतु। गोमूत्रं गोमयं मध्ये क्या भेदः अस्ति? यदा लघुशङ्का गुरुशङ्का वदामः चेत् अवगन्तुं शक्नोषि वा? न। One is a urine and one is a excreta. One is a urine. Gomutra is a mutram. Gomutram is a mutram, urine. Gomayam. And gomayam is a excreta. Gaudam. अभी तो So when I say Laghu Shanka is एक number, Guru Shanka is 2 number. जी पुनः वदतु। Oh God. Laghu Shanka. So Laghu Shanka is if having urge to pass the urine. Oh. And Guru Shanka if you want to go to a latrine. Ayyo. धन्यवाद। So these are all getting recorded, by the way. हवन सामग्रीणा साधन भूता कामधेनु सुता नंदिनी वनात् प्रत्यागता। यदा वयं कस्यचित् विषये चर्चां कुर्मः, तदा स व्यक्ति तस्मिन्नेव समये आगच्छति। वयं वदति खलु, वयं वदामः खलु, भवतः शतायुषिः जीवन्ति, शतवर्षाणि जीवन्ति, भवतः एव विषये वयं चर्चां कृतवन्तः। So we say that just because we are just telling about you, you will live 100 years. So here, just see that this is a Shubha Shukun, as we say. Shubha, something is good to happen. As we were telling about the Nandini, she immediately came. So he is like a good omen for whatever the Dileepa is supposed to get. Just as I was speaking thus, there came the cow by the name Nandini from the forest, blameless and provider of oblation to the habitual sacrificer. So, hotuhu, habitual sacrificer. Tasya shilamasti. We cannot say just once or twice if I or we, you are doing a once or twice in a year, we are not hotara. The person who is constantly doing yajna on a regular basis, he is called a hotara. Hotu, hota, hota, hotarau, hotara. Anvayartham. Iti itham evam वादिनः एव कथयतः एव होतुः हवनशीलस्य हवनकर्तुः अस्य मुनेः वसिष्ठस्य आहुति साधनं हवनसामग्रीणां कारणं यज्ञे दध्याजादि साधनभूता नंदिनी तन्नाम्नि कामधेनु सुता।
नाम इति प्रसिद्धा अभिधानम्। अनिन्द्या न निन्द्या अगर्ह्या प्रशंसनीया ब्लेमलेस धेनुः नवप्रसूता गौः। So navaprasuta is the more important thing here. Gauhu. So we can say all dhenus are gauhu, but all gauhu are not dhenus. Vanat, kananat, aranyat, avavrute, ajagama, agata, pratyagata. अस्तु एतस्मिन् कोऽपि सन्देहः नास्ति? संशयः अस्ति चेत् पृच्छतु। अस्तु अग्रे गच्छामः। वाक्यविश्लेषणं विभक्तिम् आववृते इति क्रियापदं प्रथमा विभक्तौ धेनुः नन्दिनी आहुतिसाधनम् अनिन्द्या। अत्र पश्यतु पंचमी वनात् षष्ठिः ओतुः अस्य वादिनः। अव्ययं नाम एव इति। नाम इति पदस्य अर्थः भिद्यते। sometimes it's नामन् इति शब्दस्य यदा विभक्तिरूपाणि अपि भवति, परन्तु अस्मिन् अर्थे केवलम् अव्ययरूपम् इति प्रसिद्ध इति अर्थे वर्तते। अनेन अव्ययम् अस्ति। इदानीम् आकाङ्क्षां पश्यामः। आववृते। का आववृते? धेनुः। का धेनुः? नन्दिनी नाम। कीदृशी धेनुः? अनिन्द्या। कथं भूता धेनुः? आहुति साधनम्। आहुति साधन भूता। कस्य आहुति साधनम्? अस्य मुनेः वसिष्ठस्य। कीदृशस्य अस्य? ओतुः। पुनः कीदृशस्य अस्य? वादिनः एव। द पर्सन हु वाज स्पीकिंग वादिनः। षष्ठी विभक्ति अस्ति अत्र। सो दिस आर ऑल विशेषण ऑफ अस्य वसिष्ठस्य वादिनः होतुः। दिस आर ऑल इन सिक्स्थ विभक्ति। दिस आर ऑल विशेषण ऑफ अस्य। दिस मीन्स वसिष्ठस्य। कुतः आववृते? वनात्। इति वादिनः एव होतुः अस्य आहुति साधनं नन्दिनी नाम अनिन्द्या धेनुः वनात् आववृते। वशिष्ठ दिलीप को समझा रहे थे कि भाई सुरभि तो नहीं है, आप नंदिनी की आप पूजा करो। ये बोलते समय ही साक्षात नंदिनी वन से वापस आई। इति अव्ययम् वादिनः। पद इति धातुः णिनि प्रत्ययः। सो ताच्छिल्ये। ताच्छिल्ये, you will listen this word when you go to study the Panini. Tachilyam, who has the habitual, if we say habitual performer, like Vidyarthin Shabda, Vidyam Arthaitum Shilam Yesham Te. So they are great doing the constantly the learning process or the Vidyam Arthaitum. Tadisham, one who is a मितभाषिणः। अत्र मया उदाहरणम् अपि दत्तमस्ति। भाषिन् इति शब्द ये भाषते मितभाषिन् इति। सर्वदा मितम् एव भाषितुं शीलं यस्य सः। मितं भाषितुं शीलं यस्य सः मितभाषिन् इति शब्द प्रातिपदिकं भवति। वादिन् तत्त्ववादी। तत्त्वं वदितुं शीलं यस्य सः इति तत्त्ववादी। So this is a prathama vibhakti tattvavadi iti pratipadikam tasya shashtihi tattvavadinah iti bhavati. अवगन्तुं शक्यते वा? न महोदय, पुनः वदतु महोदय। So when I say tachilye, tachilye णिनि प्रत्यय. So णिनि प्रत्ययः kada kada agacchati when you have a habit of doing a particular thing or a process. See, if we do a yagna once or twice in a year, we don't have the habit of doing the yagna. So we cannot be called a hota, right?
But Vasishtha is doing the yagna daily. So it has become a habitual performer of the yagna. So being a habit, it becomes a nini pratyaya and hotu. So he can be called a hota. So similarly, vidyarthi iti shabda asti, vidyarthin iti pratipadikam. So he goes to the school to learn every day, except maybe holidays. So it is his abhyasa. So it is not like that once in a week or once in a 15 days or once in a month we are keeping the book open and just studying. No, he's doing it on a daily basis. So tachilye inini pratyayam. He is doing a habitual doer of something. In that process, inini pratyaya bhavati. अव्ययम् एव इति अव्ययम् अस्य दकारान्त इदं सर्वनाम शब्दः पुल्लिंग षष्ठी एकवचनं होतुः प्रकारान्त होतृशब्दः प्रथमा विभक्तौ होता होता होतारौ होतारः पुल्लिंग षष्ठी विभक्ति एकवचनं होतृशब्द प्रकारान्त भवति तस्य धातुः कोऽपि वदति वा धातुः तथा धातुः प्रत्ययः वदति पिता भवति परन्तु अत्र धातुः कः होतृ ऋकारान्त भवति ऋकारान्त शब्द प्रत्ययः कः भवति होतृ प्रत्ययः इक्त प्रत्यय त्रिच् प्रत्यय त्रिच् प्रत्यय. So keep in mind that pratyayas, we like anumul pratyaya and trich pratyaya are making the pada doer, karta. Like if I say hu dhatu asya asti juhoti. So at hu dhatu plus trich pratyaya hotru. Similarly, the person who is a singer, like anul pratyaya, gayakaha, nayakaha. So he is, by using anul pratyaya, we can form a karta rupam. Similarly, here also we can say gatru, like atra gata, gatarau, gatarah shabda api bhavati. But the more important is gayak. Technically, we can use both pratyaya, but what is generally used is accepted. Like karyakartru. So karyakarta, karyakartarau, karyakartarah. These are all trich pratyanta shabdaha. Ahuti sadhanam, ahutinam sadhanam. Shashti tatpurusha. Akaranta napunsaklinga shabda prathama ekvachanam. So this is a napunsaklinga shabda ekvachanam. Anindya ninditum yogya. So first we have to say ninditum yogya nindya. Right? Na nindya is anindya. Naya tatpurushamasa. Akaranta striling shabda prathama vipaktau ekvachanam. Nandini. Now see nandayati iti nandini. Ikaranta striling shabda prathama vipakti ekvachanam. Nama atra avyayamasti. Dhenuhu ukaranta stri धेनु शब्दः प्रथमा एकवचनम् आववृते आ इति उपसर्गेण सह ऋतु वर्तने यथा वर्तते इति वयं क्रियापदं प्रयोगं कुर्मः खलु ऋतु वर्तने इति धातोः लिट् लकार रूपं प्रथम पुरुष एकवचने आत्मनेपदी लटि वर्तते वनात् अकारान्त नपुंसकलिंग वन शब्द पंचमी एकवचनम् अस्तु अस्मिन् महोदय सन्देहः एकः संशयः अस्ति आववृतेः अत्र आ उपसर्गपूर्वकम् अनन्तरम् एकं वकारः अस्ति खलु when you have a lit lakar or a dhatu belongs to a jhotyadi gana it will have a doubling right
So vavrute, it having a doubling form, like dadati, juhoti, like da dhatu, but बभूव इति babhuva, it like lit lakar, jagama, But dhatu vritti iti eva खलु? vritu vartane. So Vrit when we are vartane. doing, this is a lit lakar, little bit out of question, but still I'll try to explain. Vritu vartane, the dhatu will be vrt, and after the guna desha, it will become varta. So varta varta dhatu, then रकार रेफस्य ड्रॉप भवति ववृत. So there is a sutram called urat. So uhu at bhavati. So why it is I called urat shabda, urata uhu. So whatever be the rakarant or shabda, the shashti vibhakti and panchami vibhakti will be pituhu, hotuhu, uhu. Last ending will be uhu. So uhu ataha. So uhu will become a hrasvakara. So vr will become va vrute. Avgantum shakyate va? आम् महोदय. So if I say this is only the first part, I'm not taking the second part. First will be the dvitvam and so vrata vrata. So vrata, when we are doing abhyasa, haladi shesha, vrit will are dropping the takara. Now the remaining will be vr. So for the vr, we are making the we are dropping ru and converting into hrasvakar. So va vruta. Then the attaching of the atmani pradipaktyaya va vrute. अवगन्तुं शक्यते वा? एतावत्पर्यन्तं शङ्का नास्ति खलु? महोदय लटि or लिटि? लिटि उंड लटि उंड. लटि is vartate. This is a lit Ordinary lakar present rupam. tense. Atmanepati. Ordinary present lakara. tense is vartate. When we are saying varta, vartate, vartete, vartante, it is lat lakare. Parantu lit lakar rupam vavrute. Vavrute. When we are using ang upasarga, then avavrute. महोदय टॉप चेत किम? क्या? टॉप चेत किम? I didn't get it. What? Top pratyaya va? I'm not sure. Top. There is no pratyaya attached here. This is a tap pratyaya attached to a noun form. Striling to a noun form. Like aja. Aja is an akaranta shabda. When using a tap, will become aja. Oh. So it will be used in the nam padam. This is a kriya padam. Okay. Astu mahoday. Avavrute. So this in the kriya padam there are ting pratyayas, and in the subanta there are sub pratyayas. Okay? Subanta and tiganta. Do we have time to take one more shlok? 5-10 minutes. आम् महोदय. आम् महोदय. So now Nandinyaha Vardanam Karoti Kavihi Lalatodayamabhugnam Pallavasnigdha Patala Bibhrati Shveta Romankam Sandhyeva Shashinannavam. Kidrishi Upma Kavina Diyate Krupya Prashyantu. Lalatodayamabhugnam Pallavasnigdha Patala Bibhrati Shveta Romankam Sandhyeva Shashinannavam. Atra kavihi sanjhaya sah धेनोः सदृशी करोति, तस्य तुलनां करोति. कीदृशी कथं संभवति इति मनसि अस्माकं आगच्छति. कुत्र संध्या आकाशे सर्वत्र विद्यमाना, कुत्र एका धेनु, एतयोः मध्ये कः साम्यं भवितुं शक्यते. परन्तु इति कालिदासः खलु, उपमा कालिदासस्य विख्याता. तर्हि पल्लवस्निग्धपाटला,
पल्लव इति नूतनपत्रं यथा पत्रं जायते तस्मिन् समये तस्य रूपं कथं भवति किञ्चित् पल्लव किञ्चित् पाटलवर्ण पिङ्किश् कलर् श्वेत रक्तवर्ण युक्तं pinkish color in like and snigdham smooth. If there is a small leaf just coming out of the tree, it is having smooth body and light pink color. So this thing is comparing both with Dhenuhu as well as Sandhya. At the time of the evening, Sandhya kale api तस्मिन् एव समये तादृशम् एव चित्रं भवति दिवसः अपि नास्ति रात्रि अपि नास्ति उष्णता अपि न भवति शैत्यम् अपि न वर्तते अतः रुक्षता अपि नास्ति केवलं शीतलम् अस्ति सौम्यम् अस्ति स्निग्धम् अस्ति अतः तस्य वर्ण पाटलवर्ण सो धेनोः अपि वर्णं पाटलम् अस्ति अत्र सन्ध्यायाः वर्णनम् अपि पाटला अस्ति इदानीं सन्ध्यायाः किम् आभूषणं किं चन्द्रः शशिः अत्र शशिः नवम चन्द्रम् इति लिखितमस्ति द्वितीयाय तिथौ चन्द्रमा किञ्चित् वक्रं भवति क्रेसेण्ट् मून् वक्रं भवति खलु तादृशमेव चिह्नं तस्य ललाटे अपि अस्ति धेनोः ललाटे अपि तादृशमेव चिह्नमस्ति तादृशमेव चिह्नमस्ति रोमं like a little bit of facial hair like it's like a vakram chihnam like a crescent lalatodayam abhugnam ityukte ishad vakram little bit bent crescent like pallava snigdha patala बिभ्रति धारयन्ति श्वेत रोमांकम रोमा अंकम इत्युक्ते चिह्नं रोमन इत्युक्ते रोमन इति नपुंसकलिंग पदम like to denote the facial hair or shweta romankam those are the hair was facing making a whitish chinna like a crescent moon on her lalata on her forehead. Similarly, किमर्थं कथं किमिव दृश्यते संध्या एव शशिनं नवम यदा संध्या नवम शशिनं धारयति तादृशमेव अत्र धेनुः नन्दिनी अपि तस्याः ललाटे नवम शशिनम् इव स्मेत रोमाङ्कं धारयति आगता वनात् प्रत्यागता इति सो ललाटोदयम् आभुग्नं पल्लव स्निग्धपाटला बिभ्रति श्वेत रोमांकम संध्येव शशिनं नवम शशिनं नवम किम केन कारणेन नवम शशिनम इति कथितम सो had it been a purna chandra it will be a round shape but तस्याः ललाटे राउंड किमपि वर्तुलाकारे नास्ति खलु किंचित ईषत् वक्रम अस्ति तति नवम चंद्रम द्वितीयायाः चंद्रम द्वितीया तिथौ चंद्रमा क्रिसेंट शेप्ड मून तत्र विद्यमान अस्ति अनेन तस्य विवरणं तस्य उदाहरणं दीयते तस्य उपमानं दीयते अत्र अस्तु अत्र पदच्छेदः मया लिखितमस्ति ललाटोदयम् आभुग्नं पल्लव स्निग्धपाटला बिभ्रति श्वेतरोमाङ्कं संध्या इव शशिनं नवम अस्मिन् श्लोके सन्धि विषये कोऽपि वदति वा अहं वदामि वा महोदय हा वदतु सन्ध्येव सन्ध्या अधिकम् एव इव प्रथमे अन्य कोऽपि मा वदतु एकमेव प्रयत्नं करोतु एकमेव सन्धि अस्ति महोदय सन्ध्यमेव एकमेव अस्ति वा अन्य कोऽपि न दृश्यते ललाटोदयम् ललाटोदय एतस्मिन् सन्धि नास्ति वा सवर्णदीर्घ सन्धि नास्ति
दयम् ललाट उदय अन्य कोऽपि कृपया अन्य कोऽपि मा वदतु। सा ललाटो जानाति। उदयम् एकसमस्तपदम् एकमेव महोदय अस्ति तत्र चेत् किं सन्धि तो भवितव्यं खलु, तत्र सन्धि तो अस्ति, अस्माभिः ज्ञातव्यं ललाटः भवति। उदयम् ललाटः उदयम् ललाट अधिकम् उदय, अकार ललाट उकारयोः अधिकम् मेलनम्। उदयम् इदानीं का सन्धि भवति वदतु। अकार विसर्गस्य उकारयोः सन्धि। गुणसन्धि तर्हि केन कारणेन न उक्तवती? ललाटोदय आभुग्नम्। अ प्लस उ, ललाट उदय ओ भवति खलु। ललाटोदय माभुग्नम् पल्लव स्निग्धपाटला इतस्मिन् सन्धिः नास्ति। इदानीं वदतु। संज्ञा सन्ध्येव सन्ध्या इव सन्धयः अधिकम् इव सन्ध्या अधिकम् इव तत्रापि आ प्लस ई ए सन्धि अधिकम् इव आ प्लस सन्धि ए अधिकम् आ प्लस अधिकम् ई इव न, ए सन्धि नास्ति, सन्ध्या गुणसन्धि सन्ध्या अधिकम् इव गुणसन्धि सन्ध्या अधिकम् इव सन्ध्या अधिकम् इव ई गुणसन्धिः। गुणसन्धि ललाट अधिकम् उदयं गुणसन्धिः, सन्ध्या अधिकम् इव गुणसन्धिः। When महोदय we go ललाटोदयं तत्र सन्धिः भवति ललाटोदयम् वा? उदयम् अनन्तरम् आभुग्नं, तत्र संयोगः अस्ति। संयोगः ललाट अधिकम् उदयम् एतस्मिन् सन्धिः अस्ति। but we cannot, ललाट we should not split in that समस्तपदं न महोदय। ललाटोदयम् एकमेव पदं खलु तत्र। अस्तु, समाधे सति सन्धि भवति खलु, पण भवती जानाति न वा इति मयापि द्रष्टव्यं भवति खलु। अस्तु, अस्मिन् परन्तु अस्तु अस्मिन् समस्तपदे इति लिखितमस्ति ललाटोदयं, राइट? पर ललाट उदय अनयोः मध्ये सन्धि भवेत्। तर्हि का सन्धि इति अस्माभिः ज्ञातव्यं भवति। पदेषु सन्धयः अस्माभिः ज्ञातव्यं भवति, परन्तु यदा समस्तपदं कुर्मः तस्मिन्नपि सन्धयः ये भवन्ति एतदपि अस्माभिः ज्ञातव्यं भवति खलु। यथा नवपल्लवं सदृशं श्वेतरक्तं वक्रं द्वितीया चन्द्रं धारयन्ती सन्ध्या शोभते, तथैव नवपल्लवं सदृशं कोमलं श्वेतरक्तयुक्तं ललाटे श्वेतरोमचिह्नं धारयन्ती नन्दिनी वनात् प्रत्यागता शोभिता। अवगन्तुं शक्यते वा? यथा वक्रं द्वितीया चन्द्रं धारयन्ति नवपल्लवं सदृशीं मसृणां स्मूथ लिटिल बिट ऑयली मसृणां श्वेतरक्तमयी च सन्ध्या शोभते, तथैव ललाटे नवचन्द्राकारं श्वेतरोमाङ्कं धारयन्ती स्निग्धपाटल शोभिनी नन्दिनी वनात् प्रत्यागता। Of a soft pink color, like a new leaf, and bearing a slightly curved mark of white hair appearing on her forehead, just as the evening sky, pale red like the young shoot, bears the crescent of the new moon. अन्वयार्थं पश्यामः। पल्लव स्निग्धपाटला किसलयम् इव मसृणां पाटल वर्णमयी च धेनुः, smooth and shining like a chrysalis, new leaf. नवपल्लव सदृशा कोमला श्वेतरक्तयुक्ता नंदिनी. So her skin, her charmam was very bright yellow, bright pink in color.
ललाटोदयं मस्तके स्थितम् उन्नतियुक्तम् आभुग्नम् ईषद्वक्रं श्वेतरोमाङ्कं धवलरोमचिह्नं रोमन इति शब्द भवति टू इंडिकेट रोमन इति नपुंसकलिंग शब्द श्वेतरोमाङ्कम् इत्युक्ते चिह्नं धवलरोमचिह्नं बिभ्रति धारयन्ति शत्रान्त शब्द नवम नूतनं शशिनं चंद्रमसं संध्या बिभ्रति अरुक्षा सॉफ्ट श्वेत रक्ता संध्या वेला. So like Sandhya is also very soft, it is neither very hot, neither very cold. So it has been, what should I say? It has been given a sadrushi karanam with the Dhenu, compared with a Dhenu, Nandini. Iva yatha sthita vartamana vanat aranyat avavrute प्रत्यागता. अवगम्यते वा? क्रियापदम् एतत् क्रियापदम् अस्माभिः अध्याह्रियते आवृते. So there is a continuation of the previous shloka. So we just taken an adhyahara avavrute and vanat. Both vanat pratyagatah, vanat avavrute. These two padam we have adhyahartam. विभक्ति प्रथमा विभक्तौ पल्लव स्निग्ध पाटला बिभ्रति संध्या धेनुः धेनु अध्याह्रियते. द्वितीया ललाटोदयम् आभुग्नं श्वेतरोमाङ्कं नवं शशिनम् एतानि पदानि अव्ययम् इव. इदानीम् आववृते. इदानीं वयम् आकाङ्क्षाक्रमं पश्यामः. आववृते इति अस्माभिः अध्याह्रियते. का आववृते, का प्रत्यागता? धेनुः. कीदृशी धेनुः? पल्लवस्निग्धपाटला. किं बिभ्रति? श्वेतरोमाङ्कम्. कीदृशं श्वेतरोमाङ्कं? ललाटोदयम्. पुनः कीदृशम्? आभुग्नम्. कथमिव? पल्लवस्निग्धपाटला संध्या नवम शशिनम बिभ्रति इव. So this Pallavasniग्धपाटला is a Visheshana both for Dhenu as well as Sandhya. Pallavasniग्धपाटला संध्या अपि भवति. नवम शशिनम यथा बिभ्रति तादृशमेव धेनुः नंदिनी अपि पल्लवस्निग्धपाटला रोमाङ्कं श्वेतरोमाङ्कं बिभ्रति. अन्वयं पश्यामः. पल्लवस्निग्धपाटला नंदिनी ललाटोदयम् आभुग्नं श्वेतरोमाङ्कं बिभ्रति नवं शशिनं बिभ्रति संध्या इव वनात् आववृते. प्रत्यागता. ललाटोदयं व्याकरणशान् पश्यामः. ललाटे उदयः यस्य सः ललाटोदयः तम्. ललाटे उदयः यस्य सः बहुव्रीहि समासः तम्. द्वितीया विभक्ति. बहुव्रीहि समास अकारान्त पुल्लिंग द्वितीया एकवचनम्. आभुग्नम्. आ इत्युक्ते ईषत् भुग्नम् ईषत् भुग्नः. सो आ उपसर्ग भुज इति धातोः कृत प्रत्ययरूपम्. आभुग्नः. आभुग्नः अकारान्त पुल्लिंग द्वितीया एकवचनम्. पल्लव स्निग्धपाटला. स्निग्धा चसौ पाटला चा स्निग्धपाटला. पल्लववत् स्निग्धपाटला इति पल्लव स्निग्धपाटला. आकारान्त स्त्री प्रथमा एकवचनम्. कर्मधारय समास. बिभ्रति भ्रू. So this is a bhru. The original dhatu will be dubhrunya. Dharana poshanayoho dubhrunya dhatoho shatranta rupam. Takaranta bibhrat iti shabdah
स्त्रीलिङ्गशब्दः प्रथमा एकवचनं। बिभ्रति श्वेत चेत् भवान् बिभ्रति धारयति धारयति। धारयति। श्वेतरोमाङ्कं श्वेतानि च तानि रोमाणि। रोमन् इति शब्दस्य बहुवचन रोमाणि प्रथमा विभक्तौ। श्वेतरोमाणि कर्मधारय समासः। श्वेतरोमाणि एव अङ्कः चिह्नं। श्वेतरोमाङ्कः अवधारणापूर्वकर्पद कर्मधारय समासः। श्वेतरोमाणि एव अङ्कः कर्म अवधारणापूर्वपद कर्मधारय समासः। अकारान्त पुल्लिंग द्वितीया एकवचनं। श्वेतरोमाङ्कम्। संध्या आकारान्त स्त्रीलिंग शब्द प्रथमा एकवचनम्। इव अव्ययम्। शशिनं नकारान्त शशिन् इति शब्दः पुल्लिंग शब्दः द्वितीया एकवचनम्। शशि शशिनौ शशिनः। नवम अकारान्त पुल्लिंग नव शब्दः द्वितीया एकवचनम्। नव शशिः वयं वक्तुं शक्नुमः। नवः शशि नवः शशि। अमरकोश अत्या लिखितमस्ति स्निग्धम् इत्युक्ते चिक्कणं मसृणं सॉफ्ट स्मूथ लिटिल बिट ऑयली। पल्लवः किसलयः। अस्तु एतस्मिन् कोऽपि सन्देहः अस्ति वा? समापयामः। नास्ति महोदय। समय नास्ति अस्ति महोदय। चेत् एकमेकं श्लोकं पुनः एकवारं कुर्मः वा? न न महोदय।